पाशहन्तारं वन्दे लङ्काभयङ्करम्। नमोऽस्तु रामाय स लक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। श्रीगुरुभ्यो नमः। नमस्ते। सुन्दरकाण्डं चैप्टर 56। अथ श्रीमद्वाल्मीकिरामायणे सुन्दरकाण्डे 56 सर्गः। लङ्कातः समुत्पतनम्। ततस्तां शिंशुपामूले जानकीं पर्यवस्थिताम् अभिवाद्याब्रवीद्दृष्ट्या पश्यामि त्वाम् इहाक्षताम्। ततस्तं प्रस्थितं सीता वीक्षमाणा पुनः पुनः भर्तृस्नेहान्वितं वाक्यं हनुमन्तम् अभाषत। काममस्य त्वमेवैकः कार्यस्य परिसाधने पर्याप्तः परवीरघ्न यशस्यस्ते बलोदयः। शरैः सुसङ्कुलां कृत्वा लङ्कां परबलार्दनः मान्नयेद्यति काकुत्स्थः तत्तस्य सदृशं भवेत्। तद्यथा तस्य विक्रान्तम् अनुरूपं महात्मनः भवत्यावशूरस्य तदा त्वमुपपादय। तदर्थोपहितं वाक्यं प्रश्रुतं हेतुसंहितं निशम्य हनुमांस्तस्य वाक्यमुत्तरमब्रवीत्। क्षिप्रमेष्यति काकुत्स्थो हर्युर्क्षप्रवरैर्वृतः यस्ते युधि विजित्यारीं चोकं व्यपनयिष्यति। एवमाश्वास्य वैदेहीं हनुमान् मारुतात्मजः गमनाय मतिं कृत्वा वैदेहीम् अभ्यवादयत्। ततः स कपिशार्दूलः स्वामी सन्देशनोत्सुकः आरुरोह गिरिश्रेष्ठम् अरिष्टं हरिमर्दनः तुङ्गपद्मकजुष्टाभिर्नीलाभिर्वनराजिभिः सोत्तरीयम् इवाम्बोदैः शृङ्गान्तरविलम्बिभिः बोध्यमानमिव प्रीत्या दिवाकरकरैः शुभैः उन्मिषन्तम् इवोद्धूतैर्लोचनैरिव धातुभिः तोयौघनिष्वनैर्मन्द्रैः प्रादीतम् इव सर्वतः प्रगीतम् इव विस्पष्टैर्नानाप्रस्रवनस्वनैः देवदारुभिरत्युच्चैर्ऊर्ध्वबाहुम् इव स्थितम् प्रपातजलनिर्घोषैः प्राकृष्टमिव सर्वतः वेपमानमिव श्यामैः कम्पमानैः शरद्वनैः वेणुभिर्मारुतोद्धूतैः पूजन्तम् इव कीचकैः निःश्वसन्तम् इवामर्षात् घोरैराशीविशोत्तमैः निहारकृतगम्भीरैर्ध्यायन्तम् इव गह्वरैः मेघपादनिभैः पादैः प्रकान्तम् इव सर्वतः जृम्भमानमिवाकाशे शिखरैरभ्रमालिभिः कूटैश्च बहुधा कीर्णैः शोभितम् बहुकन्दरैः सालतालाश्च कर्णैश्च वंशैश्च बहुभिर्वृतम् लतावितानैर्विततैः पुष्पवद्भिरलङ्कृतम् नानामृगगणाकीर्णम् धातुनिष्यन्धभूषितम् बहुप्रस्रवणोपेतम् शिलासञ्चयसङ्कटम् महर्षियक्षगन्धर्व किन्नरोरगसेवितम् लतापादपसम्बाधम् सिंहाद्युषितकन्दरम् व्याघ्रसङ्घसमाकीर्णम् स्वाधुमूलफलोदकम् तमारुरोह हनुमान्
पर्वतलाक्रान्ता रम्येषु गिरिशानुषु सघोषा समशीर्यन्त शिलाश्चूर्णीकृतास्ततः सतमारुह्य शैलेन्द्रं व्यवर्धत महाकपिः दक्षिणादुत्तरं पारं प्रार्थयल्लवणाम्बसः अधिरुह्य ततो वीरः पर्वतं पवनात्मजः ददर्श सागरं भीमं मीनोरगनिषेवितम् समारुत इवाकाशं मारुतस्यात्मसम्भवः प्रपेदे हरिशार्दूलो दक्षिणादुत्तरादिशं स तदा पीडितस्तेन कपिना पर्वतोत्तमः ररास सहतैर्भूतैः प्रविशन् वसुधातलं कम्पमानैश्च शिखरैः पदद्भेरपि च द्रुमैः तस्योरुवेगोन्मथिता पादपाः पुष्पशालिनः निपेतोर्भूतले रुग्ना शक्रायुधहता इव कन्दरोदरसंस्थानां पीडितानां महौजसां सिंहानां निनदो भीमो नभो भिन्दन् हि शुश्रुवे स्रस्तव्या विद्धवसना व्याकुलीकृतभूषणाः विद्याधर्यः समुत्पेतुः सहसा धरणीधरात् अतिप्रमाणा बलिनो दीप्तजिह्वा महाविशाः निपीडितशिरो ग्रीवा व्यवेष्टन्तमहोरगाः किन्नरोरगगन्धर्व यक्षविद्याधरास्तदा पीडितं तं नगवरं त्यक्त्वा गगनमास्थिताः स च भूमिधरः श्रीमान् बलिना तेन पीडितः सवृक्षशिखरोदग्रः प्रविवेश रसातलं 10 योजनविस्तारः 30 योजनमुच्छ्रितः धरण्यां समतां यातः स बभूव धराधरः सलिलिङ्गयिषुर्भीमं सलिलं लवणार्णवं कल्लोलास्फालवेलान्तम् उत्पपातनभो हरिः इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 56 सर्गः।